ॐ गणानन्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रुणुवन् नोतिभिः सीदसादनम् ॐ यज्ञेन यज्ञमयन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानस्य चन्दयत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयवै श्रवणाय गुरुमहे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ट्यौराज्यं महाराज्यमाधिपत्यमयं समन्तपर्याये स्यात् सार्वभौमः सार्वायुष आन्तार्धात् परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकरादिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टारो मरुत्तस्यावसनगृहे आवेक्षतस्य कामप्रे विश्वे देवा सभासद इति।